नमस्कारः। अद्य ज्योतिषगणितस्य स्नातकोत्तर पाठ्यक्रमेऽस्मिन् भवतां समेषां छात्राणां मित्राणां च हृदयेन स्वागतं व्याहरामि। अद्यतनीयः यः खलु पाठः वर्तते स वर्तते 19 पाठः। एवञ्च यः खलु पाठस्य शीर्षकः वर्तते स वर्तते शङ्करबालकृष्णदीक्षितः। एवञ्च अद्यतनीयः यत् खलु पत्रं वर्तते तद्वर्तते 16 पत्रं ज्योतिषशास्त्रेतिहासः स्वशास्त्रीयनिबन्धश्च। अत्र शङ्करबालकृष्णदीक्षितमहोदयम् अवलम्ब्य अत्र व्याख्यानं विधास्यामि। अतः यत् खलु पाठस्यास्य उद्देश्यानि सन्ति वा पाठस्यास्य अध्ययनेन को लाभः भविष्यति। वस्तुतः यथा वयं जानीमः यत् प्रयोजनम् अनुद्दिश्य मन्दोऽपि न प्रवर्तते, अर्थात् प्रयोजनं विहाय वा प्रयोजनं विना न कोऽपि मन्दोऽपि जनः मूढोऽपि जनः वा कस्मिन्नपि कार्ये उद्यतो भवति, तर्हि वयं सुबुद्धाः कथम् उद्देश्यं विना अस्मिन् अध्ययनकार्ये वा कस्मिन्नपि कार्ये उद्यतो भविष्यामः। अतः पाठस्यास्य उद्देश्यानां वर्णनम् अत्र मया क्रियते। वस्तुतः यत् खलु प्रथमम् उद्देश्यं वर्तते तद्वर्तते यः खलु पाठः पठिष्यति स तु ज्योतिषशास्त्रस्य ऐतिहासिकं ज्ञानं करिष्यति वा ऐतिहासिकज्ञाने ज्योतिषशास्त्रस्य दक्षः भविष्यति। तदनन्तरं यत् खलु अपरम् उद्देश्यं वर्तते तद्वर्तते ज्योतिषशास्त्रविषये प्राचीनज्योतिषज्ञानां योगदानस्य ज्ञानविषये निबन्धादि लेखने तत्र दक्षः भविष्यति यः खलु पाठः पठिष्यति। अनेनैव प्रकारेण शङ्करबालकृष्णदीक्षितस्य वृत्तस्य सम्यक् बोधो भविष्यति वा करिष्यति च। तदनन्तरं यत् खलु अपरम् उद्देश्यं वर्तते तद्वर्तते शङ्करबालकृष्णदीक्षितस्य ज्योतिषविषये योगदानं किं वर्तते वा कानि च सन्ति तस्यापि प्रतिपादने समर्थः भविष्यति। वस्तुतः वयं जानीमः यत् कालाधीनं जगत् सर्वम् इति सर्वे जानन्ति एव। विश्वस्मिन् जगति लोकव्यवहारः कालानुसारेण एव भवति। कालेन एव ब्रह्मा सृष्टिसर्जना करोति, तदनन्तरं विष्णुः पालयति, रुद्रश्च लोकं संहरति। कालानुसारेण एव वृष्टिर्भवति, शस्योत्पादनं च भवति। वृक्षेषु फलान्यपि कालेन एव भवन्ति। प्राणिनां समस्तानि लोकव्यवहारकानि परमार्थिकानि कार्याणि कालाधीनानि एव। संसारे सम्पूर्णं दृश्यमानपदार्थाः परिवर्तनशीलाः सन्ति। अस्य परिवर्तनस्य हेतुभूतं तत्त्वमेव कालमिति उच्यते। अयं कालस्तु द्विविधः, सर्वव्यापको नित्यश्च वर्तते। भूत भविष्यत् वर्तमानश्च कालस्य व्यवहारिकाः औपाधिकाश्च भेदाः सन्ति। वस्तुतः कालस्तु एक एव, तथापि कालस्य युग अयनानि संवत्सराः ऋतवः मासाः पक्षाः दिनानि घटिकादिकानि च जगते वा जगत् नियन्त्रणार्थम् एते भेदाः मूर्तरूपेण व्यवहारार्थं कृताः। अथर्वाऋषेः मतानुसारेण कालः सर्वेषां ग्रहीता दाता कर्ता च वर्तते। मासपक्षादयः कालस्य शरीरम्, अहोरात्रं दिवसः रात्रिश्च वर्षाणि ग्रीष्म वर्षा शरत शिशिर हेमंत वसंतादि ऋतवः कालस्य इन्द्रियाणि सन्ति। एतद् कालसंज्ञकं ब्रह्मरूपेण तिष्ठति। वस्तुतः कालसंज्ञक ब्रह्मणः स्वरूपं यदि आलेखमाध्यमेन विचार्यते तदा कालस्य शरीरं मासपक्षादयः भवन्ति। तदनन्तरं वस्त्राणि अहोरात्रं दिवसरात्रिश्च। कालस्य इन्द्रियाणि ग्रीष्म वर्षा शरत शिशिर हेमंत वसंताः। अयमेव कालः प्राणिनां गतिः। कालस्य गतेः अतिक्रमणम् असम्भवः। कालक्रमेण एव ब्रह्मा इंद्रो
तत्र भूपत्यादयश्च स्वकीयं पदं प्राप्नुवन्ति। अयं कालः सर्वतन्त्र स्वतन्त्रत्वात् अपि प्राणिभ्यः कर्मानुसारेण शुभाशुभं फलं ददाति। कालस्य विधानं यस्मिन् शास्त्रे भवति तस्य अपर नाम कालविधानशास्त्रम् अर्थात् ज्योतिषशास्त्रं कथ्यते। तस्मात् इदं कालविधानशास्त्रम् इति परिभाषया च। जगद्व्यवहारे परमार्थसाधने वा कार्यारम्भे शुभकालस्य अपेक्षा भवति। तदर्थं शुभाशुभकालस्य ज्ञानाय कालविधानशास्त्रस्य अर्थात् ज्योतिषशास्त्रस्य आवश्यकता भवति। ज्योतिषशास्त्रं तु वेदस्य महत्त्वपूर्णम् अङ्गं नेत्रं वर्तते। यथोक्तमपि वर्तते यत् ज्योतिषाम् अयनं चक्षुः, अर्थात् वेदस्य षडङ्गेषु मध्ये ज्योतिषम् अति महत्त्वपूर्णं वर्तते। विना नेत्रेण किमपि द्रष्टुं क्षमाः वयं न भवामः। तथैव ज्योतिषं विना शुभकालस्य दर्शनमपि न भवितुमर्हति। अतः व्यवहारेपि ज्योतिषशास्त्रस्य अति आवश्यकता भवति। यतो हि कालज्ञानं ग्रहाधीनं वर्तते तथा सर्वं जगत् ग्रहाधीनं भवति। यथा श्लोकोऽपि वर्तते यत् ग्रहाधीनं जगत् सर्वं ग्रहाधीनां नरावराः कालज्ञानं ग्रहाधीनां ग्रहाः कर्मफलप्रदाः। अर्थात् ग्रहाधीनं चेत् शब्दस्य अर्थः क्रियते तदा ग्रहाधीनम् अर्थात् ग्रहाणाम् आश्रितं जगत् सर्वम् अर्थात् सम्पूर्णं विश्वं ग्रहाधीनम् अर्थात् ग्रहाणाम् आश्रितं नरावराः अर्थात् सर्वे मानवाः समस्तप्राणिनः। कालज्ञानम् अर्थात् समयस्य ज्ञानं ग्रहाधीनम् अर्थात् ग्रहाणाम् आश्रितं। ग्रहाः सूर्य चंद्र भौम बुध शुक्र गुरु शनि राहु केतु प्रभृतय एते ग्रहाः कर्मफलप्रदाः अर्थात् मानवेभ्यः पूर्वकृतकर्मणां फलदातारः सन्ति। वस्तुतः श्लोकस्यास्य भावार्थः भवति यत् सर्वं जगदिदं ग्रहाणाम् अधीनं वर्तते। सर्वे नराः अपि ग्रहाणाम् अधीनं वर्तन्ते। कालस्य ज्ञानमपि ग्रहाणाम् अधीनं वर्तते। यतो हि ग्रहाणां गत्यनुसारेण एव दिवारात्रिः मासवर्षादिकं भवन्ति। येनानुसारेण ग्रहाणां गत्यादि ज्ञात्वा एव कालस्य ज्ञानं भवितुमर्हति। ते ग्रहाः जन्मजन्मान्तरेषु कृतकर्मणां फलं ददति। ग्रहाणां विषये सम्यक् ज्ञानार्थं ज्योतिषशास्त्रस्य ज्ञानं परमावश्यकं भवति। तदनन्तरं यथा वयं जानीमः यत् पाठस्यास्य अध्ययनात् पूर्वं कानिचित् पारिभाषिकपदानां चर्चा अवश्यमेव कर्तव्यम्। अर्थात् पारिभाषिकपदानां ज्ञानं विना पाठस्यास्य सम्यक् बोधो न भविष्यति। अतः पारिभाषिकपदानां व्याख्यानम् अत्र मया क्रियते क्रमानुसारेण। वस्तुतः पाठेऽस्मिन् यत् खलु प्रथमं पारिभाषिकं पदं वर्तते तद् वर्तते कालः। वस्तुतः कालस्तु एक एव परब्रह्म अस्ति, किन्तु कालस्य भूत भविष्यत् वर्तमान भेदाः औपाधिकरूपेण भवन्ति। जनाः कालं मृत्युरूपेण अपि जानन्ति। ज्योतिषशास्त्रे व्यवहारार्थं कालस्य अयनं वर्षं मास पक्ष दिनतिथ्यादि भेदाः प्रचलिताः। ततः यत् खलु अपरं पारिभाषिकं पदं वर्तते तद् वर्तते प्राग्वैदिककालः। वैदिककालस्य द्वौ भेदौ स्तः। एकः प्राग्वैदिककालः, द्वितीयः संहितावैदिककालः। वैदिककालस्य प्रारम्भिकी अवस्था एव प्राग्वैदिककालो भवति। अनेनैव प्रकारेण यत् खलु अपरं पदं वर्तते तद् वर्तते कैलेण्डरः। वार्षिक तिथिपर्वादि सरलतया स्पष्टरूपेण यस्मिन् पत्रे लिखितानि भवन्ति, येन दृष्ट्वा जनाः महत्त्वपूर्णां तिथिं यथा व्रतार्थम् एकादश्यादिकं, जन्माष्टमी, रामनवमी, शिवरात्रि, नवरात्रि इत्यादिकानि पर्वाणि दृष्ट्वा शास्त्रविहितं पूजनं व्रतमादिकम् आचरन्ति। तां तिथिपर्वादि प्रदर्शनं पत्रमेव कैलेण्डर पत्रमेव लोके कैलेण्डर इति नाम्ना प्रसिद्धा वर्तते। कैलेण्डरं पञ्चाङ्गस्य संक्षिप्तं सरलस्वरूपं वर्तते। यत् खलु अपरं पदं वर्तते तद् वर्तते ख्रीष्टाब्दः। अर्थात्
आंग्लमतानुसारेण प्रचलित दिनांकं मासेन प्राप्तं वर्षम एव ख्रीष्टाब्दो भवति। अयं हि ईस्वीयो सन वर्तते। एतस्य गणनया वा एतस्य गणना ईसा मसीह कालतो भवति। शकाब्दतः 870 वर्ष पश्चात् ख्रीष्टादारंभो भवति वर्तते। तस्माद् ख्रीष्टाब्दशकतः 800 तत्र 870 वर्षम् अधिकं भवति। अनेनैव प्रकारेण एतेषां पदानां ज्ञानेन ज्योतिषशास्त्रे वा पाठस्यास्य अध्ययने सारल्यं भविष्यति। तदनन्तरं चेत् ज्योतिषशास्त्रस्य अवस्था विषये विचार्यते। ज्योतिषशास्त्रमपि अन्यशास्त्रवत् कालम् अर्थात् अवस्थाम् अतिक्रम्य आधुनिकाम् अवस्थां सम्प्राप्तं दृश्यते। ज्योतिषशास्त्रस्य विकासः 4 अवस्थासु विभक्तो दृश्यते। प्रथमं तावत् वैदिककालः, वेदाङ्गकालः, सिद्धान्तकालः, आधुनिककालश्च। वैदिककाले केचन विद्वांसः प्राग्वैदिककालं संहिताकालञ्च 2 भेदौ गृह्णन्ते। पश्यन्तु तावत् कीदृशं स्वरूपं वर्तते आलेखेऽस्मिन्। तदनन्तरं यः खलु कालः वर्तते, प्रथमः कालः वैदिककालः, तस्मिन् सम्बन्धे यदा विचार्यते तदा इदं ज्योतिषशास्त्रम् इदानीं यथा विकसितम् अस्ति तथा प्रारम्भादेव नासीत्। ज्योतिषशास्त्रमपि अन्यशास्त्रवत् कालक्रमेण पल्लवितं सन् साम्प्रतिकावस्थायां दृश्यते। वेदमन्त्राणां संकलनं यदा अभवत् तस्य कालस्य नाम वैदिककालः। वेदमन्त्राः कदा रचिताः इति तु नैव निश्चितं, परन्तु अनादिकालादेव महर्षयः समाधिकाले वेदमन्त्रान् अपश्यन्। अत एव कथ्यते यत् ऋषयो मन्त्रद्रष्टारः इति। तेषां वेदमन्त्राणां संकलनं शकात् 600 पूर्वतः 15 शतकपूर्वं यावद् अभूत् इति विविधानां विदुषां मतानुरोधेन मन्यन्ते। अतः सः कालः वैदिककालः कथ्यते। ज्योतिषविषयक व्यवहारिकं ज्ञानं तु अस्माद् वैदिककालात् पूर्वमेव आसीत्। वेदमन्त्रेषु अस्य उल्लेखो वर्तते। केन प्रकारेण अग्निः पूर्वेभिः ऋषिभिः रीड्यो नूतनैरिह अर्थात् पूर्वेभिः ऋषिभिः अग्निः ईड्यो नूतनैः इह अर्थात् पूर्वैः ऋषिभिः अग्निसम्बन्धी विवेचनम् उक्तं तन्नूतनैः अपि ज्ञायते। पुनश्च सूर्याचन्द्रमसौ धाता यथा पूर्वमकल्पयत् अर्थात् यथा पूर्वं सूर्याचन्द्रमसौ धाता रूपेण अकल्पयत् इति इत्यादि वचनात् ज्ञायते यत् वैदिककालात् पूर्वमपि ज्योतिषसम्बन्धिज्ञानं जनेषु आसीत्, परन्तु तदानीन्तने काले लेखनकलायाः अभावात् तस्य कालस्य लिपिबद्धं साक्ष्यं न मिलति। वैदिककाले ज्योतिषसम्बन्धविषयाः अपि वेदसंहितायां समायोजिताः। अस्मिन् काले ग्रहनक्षत्रादीनां प्रयोगः यज्ञादिषु प्रवृत्तये शुभाशुभकालज्ञानार्थं भवति स्म। तदनन्तरं यः खलु कालः आयाति स वर्तते वेदाङ्गकालः। ईसवीयसंवत्सरात् 1500 वर्षपूर्वतः 500 वर्षं यावत् अस्य कालस्य मर्यादा अस्ति। अस्मिन् काले एव वेदस्य षडङ्गानां व्याकरणज्योतिषादीनां स्वतन्त्ररूपेण विकासो अभवत्। अतः अस्य कालस्य नाम वेदाङ्गकालेति कथ्यते। यस्मिन् काले ज्योतिषशास्त्रस्य स्वतन्त्रग्रन्थस्य रचना अभवत्, यथा पूर्वं भवता पठितं यत् लगधाचार्येण वेदाङ्गज्योतिषस्य रचना कृता। असौ ग्रन्थः अस्मिन् काले एव तेन अकारि। वेदेषु तत्र प्रकीर्णितानां ज्योतिषतत्त्वानां सुव्यवस्थया सरलतया प्रतिपादनम् आचार्येण ग्रन्थेऽस्मिन् कृतम्। यस्मिन् नक्षत्रस्वरूपं नक्षत्रदेवताः मास ऋतु अयन संवत्सर युगादीनां मुहूर्तेत्यादीनां विविधविषयाणाम् उपस्थापनं वर्तते। तत् एतेषां विषयाणां कालक्रमेण पल्लवनं ज्योतिषशास्त्रीय सिद्धान्तग्रन्थेषु अभूत्। तदनन्तरं प्रथमं तावत् आगच्छति सिद्धान्तकालः।
यथा पूर्वम अभिहितं यद् वेदांग काले वेदांग ज्योतिषस्य रचना संजाता। यद्यपि कालस्यास्य अयमेव ग्रंथ उपलभ्यते तथापि कालेऽस्मिन् बहुवीराचार्यैः व्यास गर्ग च्यवन भृग्वादिभिः ज्योतिषशास्त्रीय तत्त्वानां प्रतिपादनं यत्र यत्र कृतं येषाम् उल्लेखः परवर्ती सिद्धांत काले ज्योतिष ग्रंथेषु अभूत्। वैदिक काले वेदांग काले च वृद्ध गर्ग भृग्वाद्याचार्यैः ग्रह नक्षत्र काल संबंधी विषयान् परिशील्य यानि मतानि प्रोक्तानि तानि बहुत्र प्रकटितानि आसन्। तेषु केषाञ्चन उल्लेखः संकेतो वा अन्यान्य ग्रंथेषु उपलभ्यते, किन्तु प्रायः कर्णपरम्परैव तेषां मतानां विविध कालेषु संक्रमणम् अभूत्। एतेषां तत्र ज्योतिषमतामाधिक्यात् ज्योतिषशास्त्रस्य स्कन्धत्रये विभागो अभवत्। ततः सिद्धान्तकाले सिद्धान्त संहिता होरा इति त्रिषु स्कन्धेषु ज्योतिषशास्त्रस्य विकासः संवृत्तः। अतएव वाराहमिहिरः स्वग्रन्थे बृहत्संहितायाम् एवम् अकथयत्, आब्रह्मादि विनिस्तृतम् आलोक्य ग्रंथ विस्तरम क्रमशः। अर्थात ब्रह्मणः विनिस्तृताः ये वेदाः तेषां क्रमः विकासात् ग्रंथस्य ज्योतिषशास्त्रस्य विस्तारो अभूत्। एवं विस्तृतस्य ज्योतिषशास्त्रस्य सिद्धान्तकाले अप्रतिमः विकासः संजातः। कालेऽस्मिन् पंचांगानाम् अर्थात तिथि वार नक्षत्र योगकरणानां स्पष्टज्ञानार्थं सूक्ष्मगणितम् अस्य कालस्य एव उपलब्धिः। शून्य संबंधी ज्ञानस्य प्रचारः तथा भूभ्रमण संबंधी ज्ञानम् अस्य कालस्य एव उपलब्धिः वर्तते। तत्र ग्रहाणाम् अवलोकनार्थं वेदप्रक्रियायाः अपि अस्मिन्नेव काले प्रचारो अभवत्। अस्मिन् काले विविध मौलिकग्रन्थानां रचना जाता। तेषु मौलिकेषु ग्रन्थेषु रामदैवज्ञकृतः मुहूर्तचिन्तामणि इत्याख्यः ग्रन्थोऽपि अस्य कालस्यैव उपलब्धिः वर्तते। अस्य कालस्य प्रमुखरचनाः वस्तुतः बहूनि सन्ति। पश्यन्तु तावत् आलेख्येऽस्मिन् आर्यभट्टेन रचितम् आर्यभट्टीयं, वाराहमिहिरेण रचितं लघुजातकं, बृहज्जातकं, बृहत्संहिता, विवाहपटलं, योगयात्रा, पंचसिद्धान्तिका इत्यादि। तदनन्तरं भास्कराचार्येण रचितं सिद्धान्तशिरोमणिः, कर्णकुतूहलं, कमलाकरेण रचितं सिद्धान्ततत्त्वविवेकः इत्यादिनः। तदनन्तरं वर्तते आधुनिककालः। 1600 ईस्वीतः आरभ्य वर्तमानकालं यावत् आधुनिककालः प्रचलति। आधुनिककाले ज्योतिषशास्त्रस्य विविध क्षेत्रेषु विकासो गोचरीक्रियते। प्राप्ते साम्प्रतिके काले ज्योतिषशास्त्रस्य गणना हेतवे विविध संगणकोपकरणानि अपि निर्मितानि। वेदकार्याय विभिन्नानि आधुनिकयन्त्राण्यपि निर्मितानि सन्ति। ज्योतिषशास्त्रस्य न केवलं सिद्धान्तस्कन्धे विकासो जातो, अपितु मानवोपरि ग्रहाणां फलज्ञानार्थं विविधाः जातकग्रन्थाः अपि विरचिताः वर्तन्ते। पंचांगस्य महत्त्वमपि पदे पदे दृश्यते। सामुद्रिकविज्ञानं, हस्तरेखाविज्ञानं, वास्तुविज्ञानं, भूकंपविज्ञानं, वर्षाविज्ञानम् इत्यादि बहवः शाखा प्रशाखा प्रस्फुटिताः सन्ति। यद्यपि एते विषयाः पूर्वम् अपि आसन्, परन्तु स्वतंत्र विज्ञानरूपेण एतेषां विकासः प्रचारश्च अस्य कालस्य एव उपलब्धिः अस्ति। आधुनिककालस्य महत्वपूर्णो विद्वांसो नीलाम्बर झा, बापूदेव शास्त्री, वेंकटेश केतकर, पंडित सुधाकर द्विवेदी, शंकर बालकृष्ण दीक्षितः, केशवः गणेश दैवज्ञः, रामचंद्र दैवज्ञः इत्यादयः। तत्र अवस्थाक्रमेण चेत् यदि विचार्यते सारिणी माध्यमेन तदा कीदृशं स्वरूपं भवति पश्यन्तु तावत्। प्रथमं तावत् आगच्छति वैदिककालः। तस्य समयः वर्तते 600 1500 शक पूर्वं यावत्। रचनाकार विद्वांसः के सन्ति?
लेखनकलायाः अभावः आसीत्। तदनन्तरम् आयाति वेदाङ्गकालः। 1500 ईसा पूर्वतः 500 ईसा पूर्वं यावत् तत्र आचार्यः वर्तते लगधाचार्यः। अनेनैव प्रकारेण यः खलु तृतीयः कालः वर्तते स वर्तते सिद्धान्तकालः। सिद्धान्तकालस्य ज्ञानं तु 500 ईस्वीयतः 1600 ईस्वी यावत् वर्तते। अस्मिन् काले आचार्यः वर्तते आर्यभट्टः, वाराहमिहिरः, भास्कराचार्यः, कमलाकरभट्टप्रभृतयः। तदनन्तरं वर्तते आधुनिककालः, अर्थात् 1600 ईस्वीयतः अद्यावधि पर्यन्तम्। गणेशदैवज्ञतः क्रमशः विद्वान् स्वकीयां रचनां प्रस्तुवन्ति। अतः पाठेऽस्मिन् आधुनिककालस्य शङ्करबालकृष्णदीक्षितस्य विषये अध्ययनम् अपेक्षते। श्रीशङ्करबालकृष्णदीक्षितस्य भारतीयज्योतिषशास्त्रे महोपकारं वर्तते। अतः अत्र शङ्करबालकृष्णदीक्षितस्य विषये अध्ययनं करिष्यामः। वस्तुतः शङ्करबालकृष्णदीक्षितस्य स्थितिकालः 30 शताब्दे वर्तते। शङ्करबालकृष्णस्तु सिद्धसरस्वती ज्योतिर्विद् आसीत्। शङ्करबालकृष्णदीक्षितस्य ज्योतिषफलकथने वाणी मिथ्या न भवति स्म। श्रीशङ्करबालकृष्णस्य जन्म 350 ख्रीष्टाब्दे अभवत्। तथा च दीक्षितमहोदयस्य निधनं 45 वर्षे अल्पवयसि एव सञ्जातम्। जीवनस्य प्राप्ते काले एव ज्योतिषजगति एतावती ख्यातिम् अर्जितवान्। तत्र शङ्करबालकृष्णदीक्षितस्य पूर्ववर्ती ये ज्योतिर्विदाः आसन् ते तु ग्रहलाघवकार गणेशः, सिद्धान्तशेखरस्य प्रणेता ज्ञानराजो, मध्यग्रह सिद्धिकर्ता नृसिंहः, सुधा मंजरीकरकारो रघुनाथः, ग्रहपोधस्य रचनाकारो नागेशः, सिद्धान्तसार्वभौमकारः मुनीश्वरः, मकरन्द विवरणनित्यस्य लेखकः दिवाकरः, सिद्धान्ततत्त्वविवेकारः कमलाकरः, सिद्धान्तचूडामणिकर्ता रङ्गनाथः, सर्व सिद्धान्तराजग्रन्थकर्ता नित्यानन्दः, कर्णकौस्तुभस्य लेखकः कृष्णः, पंचांगकौतिकनिर्माता रत्नकण्ठः, तदनन्तरं फत्तेसाह प्रकाशकारो जटाधरः, सूर्यसिद्धान्तस्य किरणावली टीकाकर्ता दादा भट्टः, सिद्धान्तसम्राट प्रकाशकः जयसिंहः, कर्णग्रन्थकर्ता शङ्करः, तदनन्तरं ग्रहचिन्तामणिप्रणेता मणिरामः, यन्त्रराजघटनाकारो मथुरानाथः, तत्र गोलानन्दग्रन्थप्रणेता चिन्तामणिदीक्षितः, खेटकृतिर्कर्ता राघवः, तिथिपारिजातप्रणेता शिवः, ग्रहविज्ञानसारणी निर्माता दिनकरः, सरलत्रिकोणमिति रचनाकारः वापुदेवः, गोलप्रकाशकारो नीलाम्बरः, ग्रहसाधनकोष्ठग्रन्थप्रणेता विनायकः, साधनपञ्चाङ्ग निर्माता रघुनाथः। अनेनैव प्रकारेण ज्योतिषशास्त्रनामक ग्रन्थस्य लेखकः कृष्णः, पंचांग सायनसार प्रणेता वामनकृष्णः, ज्योतिर्गणितम् इत्यस्य लेखकः केतकरः, सिद्धान्तसारकर्ता विनायक पाण्डुरङ्गः, गणकतरङ्गिणीकर्ता सुधाकरः इत्यादयः शङ्करबालकृष्णदीक्षितस्य पूर्ववर्ती ज्योतिषशास्त्रीय विद्वांसः आसन्। सिद्धांत ज्योतिष जगति समुपासकेषु ज्योतिर्विद्वत्सु मध्ये शङ्करबालकृष्णदीक्षितो अन्तिमो विद्वान् आसीत्, य एतावन्तं महत्वपूर्णं ग्रन्थं विरचितवान्। शङ्करबालकृष्णदीक्षितः भारतीयज्योतिषशास्त्रं विरच्य भारतीयज्योतिषशास्त्रे स्वकीयं योगदानं भारतीयज्योतिषशास्त्रक्षेत्राकाशं प्रकाशितम्। सम्प्रति वयं ज्योतिषानुरागिणः शङ्करबालकृष्णदीक्षितस्य ज्योतिषविषयकं योगदानं न विस्मरामः। यदा शङ्करबालकृष्णदीक्षितस्य रचनाविषये यदा विचार्यते तदा शङ्करबालकृष्णदीक्षितस्य रचना भारतीयज्योतिषं मराठीभाषायां निबद्धा सति विश्वकोश एव अस्ति। अयं तु प्रथमो ग्रन्थः। अस्य रचना 10+18 शताब्दे अर्थात 88+18 ईसवीये संजाता। असौ हि स्वप्रकृतिकः प्रथमो ग्रन्थः।
अयम ही भारतीय ज्योतिषशास्त्राख्यो ग्रंथः 18+18 शकाब्दे तदनुसारं 96+18 ईस्वीये प्रथमं प्रकाशितो अभवत्। इतः पूर्वं बापुदेव महोदयेन ज्योतिषाचार्य तत्र ज्योतिषाचार्याणां यशवर्णनं सुधाकरेण गणकतरङ्गिणी च प्रणीता, किन्तु भारतीय ज्योतिषशास्त्रम् अपेक्षया तौ ग्रन्थौ एकाङ्गिनौ एव। भारतीय ज्योतिषशास्त्र नामके ग्रन्थेऽस्मिन् ज्योतिषशास्त्रस्य भारतीय समग्र चिन्तनेन परिपूर्णं विद्यते। सांगोपांगरूपेण ग्रन्थेऽस्मिन् भारतीय ज्योतिषशास्त्रस्य विषयं निरूपितं वर्तते। तत्र 96+18 ईस्वीये शङ्करबालकृष्णदीक्षितः प्रथम भारतीय कैलेण्डर इत्यस्य निर्माणम् अकरोत्। तत्र 96+18 ईस्वीये भारतीय ज्योतिषशास्त्रस्य अर्थात् भारतीय ज्योतिषशास्त्रेतिहासः दीक्षितेन लिखितस्य प्रकाशनम् अभवत्। अत्र सारणी माध्यमेन प्रदर्श्यते यत् शङ्करबालकृष्णदीक्षितस्य परिचयः बोधक सारणी। जन्म 350+18 ईस्वीये। प्रसिद्धा रचना भारतीय ज्योतिषशास्त्रं भारतीय कैलेंडरं च। पूर्ववर्ती ज्योतिषज्ञः सुधाकरः। उपाधि सिद्ध सरस्वती ज्योतिर्विद। आयुः 45 वर्षाणि। एवञ्च मृत्युः 98+18 ईस्वीये अभवत्। अनेन प्रकारेण शङ्करबालकृष्णदीक्षितस्य परिचयः भारतीय ज्योतिषशास्त्रे प्राप्यते अस्माभिः। स तु एकः महान् ज्योतिषिकः आसीत्। तेन रचितः ये सिद्धान्ताः सन्ति तेषाम् अपि अध्ययनं छात्राः कुर्वन्ति, विद्वांसः अपि कुर्वन्ति च। तत्र पाठस्यास्य चेत् सारांशरूपेण अध्ययनस्य इच्छा वर्तते तर्हि का वर्तते पाठस्यास्य सारांशिका। वस्तुतः शङ्करबालकृष्णदीक्षितस्य जन्म 350+18 ईस्वीये अभवत्। श्रीशङ्करबालकृष्णदीक्षितस्तु सिद्धसरस्वती ज्योतिर्विद आसीत्। दीक्षित महोदयेन भारतीय ज्योतिषशास्त्रम् अर्थात् भारतीय ज्योतिषशास्त्रेतिहासग्रन्थः 88+18 ईस्वीये रचितं। तत्र 96+18 ईस्वीये प्रथमं भारतीय कैलेण्डरम् इत्यस्य निर्माणम् अकरोत्। शङ्करबालकृष्णदीक्षितस्य निधनं 98+18 ईस्वीये अभवत्। श्रीशङ्करबालकृष्णदीक्षितस्य पूर्ववर्ती ज्योतिर्विद् सुधाकरः आसीत्। अनेन प्रकारेण पाठस्यास्य अध्ययनादेव भारतीय ज्योतिषशास्त्रस्य इतिहासे ज्ञानं भविष्यति एव, अपितु शङ्करबालकृष्णदीक्षित महोदयस्य विषयेपि प्रचुर सूचना समुपलभ्यते। अतः अनेन प्रकारेण पाठस्यास्य परिपूर्तिर्भवति, परिपूर्तिम् एति च। इत्युक्त्वा प्रणमामि, विरमामि। जयतु संस्कृतं, जयतु भारतम्।